श्रीधन्वन्तरि स्तोत्रम्। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशम्। ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं। मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात्। हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगो यमाशु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः। पापादपैति मनसा यति भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः। पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः। अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा। धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति। यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके। क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः। अच्युतानन्त गोविन्द विष्णो नारायणामृत। रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धम धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशम्। ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं। मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात्। हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगो यमाशु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय
आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः धं धन्वन्तरये नमः धं धन्वन्तरये नमः धं धन्वन्तरये नमः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान्मे नाशया शेषान् आशु धन्वन्तरे हरे धं धन्वन्तरये नमः धं धन्वन्तरये नमः धम धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः धं धन्वन्तरये नमः धं धन्वन्तरये नमः धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः।
धन्वन्तरिश्च भगवान् स्वयमासदेवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे धं धन्वन्तरये नमः धं धन्वन्तरये नमः धम धन्वन्तरये नमः ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः धं धन्वन्तरये नमः धं धन्वन्तरये नमः धं धन्वन्तरये नमः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः धन्वन्तरिश्च भगवान् स्वयमासदेवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे धं धन्वन्तरये नमः धं धन्वन्तरये नमः धम धन्वन्तरये नमः ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय
त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणि योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमासदेवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धम धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणि योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय
आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः धं धन्वन्तरये नमः धं धन्वन्तरये नमः धं धन्वन्तरये नमः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमासदेवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान् मे नाशया शेषान् आशु धन्वन्तरे हरे धं धन्वन्तरये नमः धं धन्वन्तरये नमः धम धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकलैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः धं धन्वन्तरये नमः धं धन्वन्तरये नमः धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः।
धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे धं धन्वन्तरये नमः धं धन्वन्तरये नमः धम धन्वन्तरये नमः ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः धं धन्वन्तरये नमः धं धन्वन्तरये नमः धं धन्वन्तरये नमः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे धं धन्वन्तरये नमः धं धन्वन्तरये नमः धम धन्वन्तरये नमः ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय
त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणि योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमासदेवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान् मे नाशया शेषान् आशु धन्वन्तरे हरे। धं धन्वन्तरये नमः। धं धन्वन्तरये नमः। धम धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणि योगो यमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय
आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः धं धन्वन्तरये नमः धं धन्वन्तरये नमः धं धन्वन्तरये नमः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिश्च भगवान् स्वयमासदेवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभीषज अयं शिवाभिमर्षणः अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान् मे नाशया शेषान् आशु धन्वन्तरे हरे धं धन्वन्तरये नमः धं धन्वन्तरये नमः धम धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरहरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्तलगतं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यति भक्तिनम्रः धं धन्वन्तरये नमः धं धन्वन्तरये नमः धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवा धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक् एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः।
धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवापचार्धा आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जह्नवीतोऽयं वैद्यो नारायणो हरि अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषज अयं शिवाभिमर्षणः अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे धं धन्वन्तरये नमः धं धन्वन्तरये नमः धम धन्वन्तरये नमः ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः श्रीधन्वन्तरिस्तोत्रम् श्रीधन्वन्तरिदेवार्पणमस्तु ॐ श्रीधन्वन्तरिदेवाय नमः।